सर्वेभ्यः नमो नमः। मम नाम सचिनः। अहं केन्द्रीयसंस्कृतविश्वविद्यालये भोपाल्-परिसरे शिक्षाचार्य प्रथमवर्षस्य छात्रः अस्मि। मम विषयः अस्ति शास्त्रशिक्षणे मौखिकपद्धतिः, अनुचिन्तनं, प्रतिपत्तिः च। अद्य वयं सर्वे एतस्य विषये किञ्चित् पठिष्यामि। शास्त्रशिक्षणं मौखिकपद्धत्याः अनुचिन्तनमिति प्रतिपत्तिः, यतः सा निष्क्रिय अध्ययनं, संवादाभावं च जनयति। यया छात्राणां विज्ञानात्मकचिन्तनं, प्रायोगिकज्ञानं च न प्राप्यते। मौखिकपद्धतिः एकादिशाप्रवाहेण सामग्रिवितरणं करोति, यतः छात्राः शान्ताः श्रोतारः एव भवन्ति, न तु सक्रियकर्तारः। मौखिकपद्धतिः तेरदोषाः। मौखिकपद्धतिः छात्राणां निष्क्रियता प्रापयति, यया स्मरणं न्यूनं, विवेकचिन्तनं च दुर्बलं भवति। शास्त्रशिक्षणे अथवा शास्त्रविषये प्रायोगिकक्रियायां दृश्यसामग्री शेषात् आवश्यकतां तु तन्त्र संवादं न्यूनयति, शङ्कानिराकरणं च न करोति। आधुनिकशिक्षणसिद्धान्तेषु क्रियाशीलता, वैयक्तिकभेदानां च सम्मानं प्राधान्यं प्राप्नोति। यतः मौखिकपद्धतिः तत्सिद्धये अनुपयुक्ता न भवति। शास्त्रशिक्षणस्य विशेषताः: शास्त्रशिक्षणं प्रायोगिकम्, अवलोकनाधारितं च अस्ति, यत्र छात्राः विज्ञानप्रक्रियां स्वयम् अनुभवन्ति। मौखिकपद्धतिः तु सैद्धान्तिकमात्रं ज्ञानं ददाति, न तु हस्तप्रज्ञानं वा वैज्ञानिकपद्धतिं शिक्ष्यते। आधुनिकविधयः यथा प्रोजेक्ट् वर्कः, प्रयोगशाला क्रियायाः च शास्त्रशिक्षणाय अनुचिन्ताः भवन्ति। वैकल्पिक उपायाः, प्रायोगिकक्रियाः, मॉडल निर्माणं च विज्ञानचिन्तनं प्रेरयति। समूहचर्चा, प्रश्नोत्तरविधिः संवादं वर्धयति। संसाधनानि डिजिटल सिम्युलिकेशनं च रुचिं जनयति। एतः सर्वं विषयः अस्ति। धन्यवादः।